तन्नो सूर्यः प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ महालक्ष्मै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। नानात्वन्ति पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मयः परमेश्वरः यानि कानि च पापानि जन्मान्तरे कृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणायां पदे पदे। सौराष्ट्रे सोमनाथं च जैनियम् अहङ्कारमङ्कारमं जयनाथं सुदाकिन्या भीमशङ्करं वन्दे तु रामेशं नागेशं नारुकामणि वाराणस्यातु विश्वेशं त्र्यम्बकं गौतमीतटे कुसुमेशं शिवालये ज्योतिर्लिङ्गानि सायं प्रातः पदेन नं कृतं पापं विस्मरेण विनश्यति। नागेन्द्रहराय त्रिलोचनाय भस्मान्नराय महेश्वराय नित्याय सिद्धाय